व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य येन विधिस्तदन्तस्य सूत्रस्य विषये विचारः प्रवर्तते। अत्र स्वरूपं शब्दस्य शब्दसंज्ञा अनेन स्वरूपम् इत्यस्यापि अनुवृत्तिर्भवति। येन इति विधानक्रिया निरूपित करणे तृतीया विभक्तिः कारक विभक्तिः बलवत्वात् न तु हेतौ नापि कर्तरि कृतयोगे षष्ठ्या बाधात्। येन विधिः येन इति विशेषणस्य ग्रहणं भवति। विधिः इत्यत्र विधीयते यः स विधिः। अत्र कर्मणि की प्रत्ययः वर्तते। अतः अत्र येन इति विशेषणं, तो विशेषणं तस्य संज्ञा स्यात् स्वस्य च रूपस्य इत्यर्थः एतस्य सूत्रस्य भवति। अर्थात् यद् विशेषणं भवति तदन्तस्य संज्ञा भवति, स्वस्य च रूपस्यापि संज्ञा भवति। एवं रूपेण कश्चन विचारः तत्र दत्तः वर्तते। भाष्यकारः अत्र सर्वमपि सम्यक् व्याख्याति। सम्पूर्ण विषयः तत्र समागतः वर्तते। अत्र प्रथमः एव प्रश्नः अत्र भवति यत् येन विधिस्तदन्तस्य सूत्रविषये यथा विचारः प्रवर्तते, मन्ये यमुद्दिश्य विधिः सः तदन्तस्य संज्ञा भवति इत्यर्थः चेत् क्रियते, तर्हि इको यणचि इत्यत्रापि एतस्य सूत्रस्य प्रवृत्तिः स्यात्। अत्र एकम् उद्दिश्य यण् विधिः भवति इति कृत्वा अत्र इक इत्यत्रापि तदन्त विधिः स्यात्। तेन इगन्तस्य यण् स्यात् अच् इति अर्थः एतस्य स्यात्। अर्थात् इगन्तस्य स्थाने यण् भवति। इको इति सूत्रस्य प्रयोगाः अनेके सन्ति। अत्र भाष्यकारः तद्यत्र मध्वत्र इति प्रयोगद्वयमत्र प्रदर्शितम्। यतोहि अत्र इको इत्यत्र शब्दानुशासन प्रस्तावात् शब्दस्वरूपम् इका विशिष्यते। अतः अत्र शब्दस्वरूपम् इति विशेष्यं भवति, इका इति विशेषणम्। अतः इगन्तस्य स्वस्य रूपस्य अत्र एवं रूपेण यण् प्रसङ्गः स्यात् इति आदाय एवं भूतः विचारः अत्र पूर्वपक्षिणः भवति। तदा उच्यते अस्तु तावत्, अर्थात् एवम् अर्थे कृतेपि कश्चन दोषः न भवति। अलोन्त्यस्य इति सूत्रं तत्र उपतिष्ठते। तेन अलः अन्त्यस्य विधया भवन्ति। अन्त्यः तत्र इक् भवति, दधि इत्यत्र इकारः, मधि इत्यत्र उकारः, तत्र यणादेशे कृते सद्यध्यत्र मध्वत्र इति सिद्ध्यति, न कश्चन दोषः स्यात्। अत्रापि आक्षेपः भवति नैवं शक्यं ये अनेकाल आदेशाः तेषु दोषः स्यात् एचो यवायावः। अर्थात एवं भूता ये
उद्देश्य विशेषाः सन्ति ये अन्ते भवन्ति। तत्रापि तत्र अलमात्रं विधि भवति, तदा तथा इत्थं भवितुम् अर्हेत्, अलन्त्यस्य अन्त्यस्य स्यात्। किन्तु ये अनेकाल आदेशाः सन्ति तत् एतत् सूत्रं प्रबाद्य अनेकालस्य सर्वदा सम्पूर्णस्य स्थाने आदेशः स्यात्। तेन चयनं यवनं जयं तत्र चयनं जयनम् इत्यादि स्थलेषु चीचय धातोः जी जय धातोः अत्र ल्युटि सति अनादेशे तत्र ची अन जी अनित्यवस्थायाम् अत्र सार्वधातुक सूत्रेण गुणे सति जे अन चे अन इत्यवस्थायाम् संपूर्णस्य स्थाने अयादेशः तेन अयनम् इत्येव रूपं स्यात्, चयनं जयनम् इति रूपं न स्यात् इति अयं दोषः तत्र आपतति। चेदुच्यते एवं न भवितुम् अर्हति, यतोहि निर्दिश्यमानस्यादेशाः भवन्ति इति नियमः। निर्दिश्यमानस्यादेशाः भवन्ति इति नियमात् अत्र केवलम् एकारस्य स्थाने एव अयादेशः स्यात्, अनेकाल्त्वेपि तेन दोषः न स्यात्। तदा उच्यते यतोहि एतस्य परिहारः अन्यः भवति इति कृत्वा अयं परिहारः भाष्यकारेण नाश्रितः। तेन ज्ञायते एतद् विषये निरीस्यमानस्य आदेशः भवन्ति इति परिभाषा न प्रवर्तते इत्यर्थः। फलतः अत्र भाष्यकारः कथयति नैष दोषः, यथैव प्रकृतिस्तदन्तविधिर्भवति एवम् आदेशतोऽपि भविष्यति। अत्र किं स्यात्, अर्थात् उभयत्र तदन्तविधिः स्यात्, उद्देश्येऽपि तदन्तविधिः स्यात्, विधेयेऽपि तदन्तविधिः स्यात्। तेन एजन्तस्य स्थाने अयन्तः आदेशः, अवन्तः आदेशः, आयन्तः आदेशः, आवन्तः आदेशः स्यात्, तेन कश्चन दोषः। तत्र एजन्तस्य आयद्यन्तः आदेशाः भविष्यन्ति एवं रूपेण एतस्य व्याख्यानं क्रियते, अतः न कश्चन दोषः। तत्र चे इत्यस्य स्थाने एकारन्तस्य स्थाने अत्र अयन्त आदेशः जय इति स्यात्, चय इति स्यात्। वर्णसम्मेलने सति चयनं जयन इति भवति, न कश्चन दोषः इत्यर्थः। एवं यदि चैव क्वचित् वैरूप्यं तत्र दोषः स्यात्। यत्र क्वचित् वैरूप्यं भवति तत्र दोषः भवतु, अत्र तु न भवितुम् अर्हति। यत्र क्वचित् वैरूप्यं स्यात् तत्र दोषः स्यात्। अत्रापि यथा तत्र खट्वा इन्द्रः अत्र वर्तते, आद्गुणः इति निर्गुणे सति खट्वेन्द्रः इति रूपं सिद्ध्यति इत्यादौ किं स्यात्, अत्र तत्र अवर्णान्तस्य समुदायस्य अजादेश गुण प्रसंज्ञा तत्र वैरूप्य प्रसंगः स्यात्। अतः तत्र निर्दिश्यमानस्य आदेशः भवन्ति इत्यस्य परिभाषया स्वरूपं न भवति, यतोहि तत्र विशेषतया षष्ठ्यन्तस्य अनिर्देशात् यद्यपि एकः पूर्वपरयोः इति अधिकारस्य अत्र सत्त्वात् एकः पूर्वपरयोः इत्यत्र षष्ठी वर्तते, किन्तु सा षष्ठी साधारणी षष्ठी वर्तते। तदाय तदन्त विध्युपस्थित रूप सामर्थ्यस्य अत्र अभावात् तत्र प्रवृत्ति न स्यात् इत्यर्थः। अतः अत्र दोषः पतति। अग्रे उच्यते एवं अयं दोषस्तु अस्त्येव, द्वितीयः अपि कश्चन दोषः भवति। अपि च आन्तरंग बहिरंगे न प्रकल्पेयाताम्। अंतरंगम कार्यम बहिरंगम कार्यम कथम भवति एतस्य निश्चयेन एव न भवितुमर्हति। तत्र दोषः कः स्यात्, भवतु निश्चयेन न भवेत् नाम। तदा उच्यते स्योनः स्योन
इत्यस्य सिद्धि न स्यात्। अत्र स्योनः इति रूपं कथं सिद्ध्यति? तत्र शिव धातुः बाहुल्कात् औणादिके न प्रत्यये कृते सति शिव न इत्यवस्थायाम् अत्र गुणः प्राप्तः भवति व लोपः प्राप्तः भवति ऊठ प्राप्तो भवति। कार्यत्रयस्य प्रसंगः जायते। तत्र अबाधत्वात् ऊठावलोपः बाध्यते, गुणः अंतरंगत्वात् बाध्यते। एवं रूपेण स्थितिः भवति। साम्प्रतं अनया रीत्या किं भवति? अत्र शिव न इत्यवस्थायां वकारस्य लोपे ऊठ इत्युकार नकारम् आदाय उकारस्य गुणे सि उन इत्यवस्थां यणि सति स्योनः इति सिद्ध्यति। किन्तु अत्र बाधत्वात् ऊठा तत्र ऊठ विधानेन वलोपस्य बाधा भवति। गुणः अंतरंगत्वात् तत्र वलोपं बाध्यते। कथम अंतरंग बहिरंग भाव अत्र वर्तते? तो गुणः हि यः वर्तते तो गुणस्य अत्र प्राप्तिर्भवति पुगंत लघुधसित सूत्रेण। तो पुगंत लघु पद गुणः तत्र अंग संबंधनीम इग लक्षणां लघ्वीं उपधाम आर्धातुकं चाश्रयति। ऊठा है ऊठ यह वर्तते सह वकारांतम अंगम अनुनासिकादिकं च प्रत्ययम अपेक्षते। फलतः गुणापेक्षया अल्पनिमित्तकत्वात् ऊठ अंतरंगः भवति। एवं तत्र गुणे कृते तत्र ऊठि कृते सति गुणः प्राप्नोति अनन्तरं यणादेशः रूपेण सिद्ध्यति। अत्र वारणादांगम बलीयः इति परिभाषा अपि नात्र प्रवर्तते। कथं? तत्र नानाश्रयेण भवति एषा परिभाषा न प्रवर्तते। यत्र एकाश्रये अंगकार्ये एव एतस्य प्रवृत्तिः भवति। यथा क्री धातुः घञ् प्रत्यये कृते सति यण वृद्धि प्राप्तौ तत्र वारणादांगम बलीय इति कृत्वा अत्र आंगकार्यं बलवान् भवति। फलतः अत्र गुणे सति कार इति रूप वृद्धौ सत्यां कार इति रूपं सिद्ध्यति। 19 तत्र तदन्त विधि तदादि विधि चेत् स्यातां तदा यणादेशस्य अंतरंगत्वात् परत्वात् अत्र गुणः स्यात्। एवं रूपेण अत्र विचारः भवति। तेन अंतरंग बहिरंग भावस्य स्थितिः सम्यक् न भवितुमर्हति इति कृत्वा अयमपि दोषः भवति अत्र। यतोहि अत्र ऊन शब्दम् आश्रित्य अत्र यणादेशस्य प्राप्तिः, न शब्दम् आश्रित्य अत्र गुणः प्राप्तिः। अत्र यण् भवति अंतरंगः, गुणः भवति बहिरंगः। अत्र पूर्वं यणः स्यात्, गुणः न स्यात् इत्यर्थः। अत्रोच्यते तृतीयः दोषः भवति एतस्मिन् पक्षे अलविधिश्च न प्रकल्पेत। अर्थात अलोन्त्यस्य युक्तस्य अपि प्रवृत्तिर् न स्यात्। कथं? तत्र यथा द्यौः पन्थाः अत्र दिव शब्दात् सुप्रत्ययः, पथिन शब्दात् सुप्रत्ययः। दिव इत्यत्र दिव औत् इत्यनेन औत् इत्यस्य प्राप्तिर्भवति। पथिन इत्यत्र अत्र अस्ति सत्यक्षणामनयने तत्र सूत्रं वर्तते। तेन अत्र आत्वं प्राप्तं भवति। अत्र आत्वस्य प्राप्तिः कुत्र स्यात्? अलोन्त्यस्य चेत् अत्र प्रवृत्तिः स्वीक्रियते। तर्हि द्यौ प्रन्थाः इत्यत्र अलोन्त्यस्य इति आदेशः न प्राप्नुयात्। यतोहि कदाचित् अत्र पथिन इत्यत्र तत्र आकारादेशः स्यात्, तो कदाचित् पथिन इत्याकारः स्यात्, कदाचित् थिन इत्यस्य स्यात्। तो एवं अत्र दोषः भवति।
और अनेकालशि सर्वस्य इत्येतत् सर्वस्यैव स्यात् इति नियमार्थं स्यात्। तो अनया रीत्या एतस्य स्थितेः सत्त्वात् अत्र एवं तत्र दिवः इत्यत्र संपूर्णस्य दिवस्य स्थाने स्यात्, अथ तत्र वकारस्य लोपे कृते सति तत्र द्यौः इति रूपात् वकारादेः तत्र औत् न स्यात्। एवं एते दोषाः आपतन्ति तस्मिन् विषये। अतः अत्र किं करणीयम्? अलविधिश्च अत्र प्रकल्पिता न स्यात्। तो यत्र आत्मविधायकं यत् सूत्रं वर्तते पति मत् त्रिभुक्षा मात् अनेन सूत्रेण आकारान्तादेशः भवति। तदा उच्यते तस्मात् प्रकृते तदन्त विधि। एतस्य विषये भाष्यकारः कथते तदन्त विधि कुत्र भवति? प्रकृते भवति इति वक्तव्यम्। सर्वस्य कार्यस्य तदन्त विधि प्रकृते भवति सर्वत्र। एवं रूपेण वाक्यं तत्र करणीयम्। तेन प्रकृतेव तदन्त विधि स्यात्, अन्यत्र न स्यात्। भाष्यकारः कथयति न वक्तव्यम्, केवलं सूत्रेणैव सर्वस्य आक्षेपस्य समाधानं भवितुमर्हति। प्रकृते तदन्त विधि तत्र न करणीयम्। कथं स्यात् सूत्रेणैव स्वरूपस्य व्याख्यानम्? उच्यते येन इति करणे एषा तृतीया। तो अन्येन च अन्यस्य विधिर्भवति, अर्थात् अन्यस्य स्थाने अन्येन विधानं भवति। कथं? तद् यथा देवदत्तस्य समासं सरावैरोदनेन च यज्ञदत्तः प्रतिविधत्ते। अर्थात् देवदत्तस्य समासं तत्र शरावैः ओदनेन च भवति। तो शरावैः ओदनेन च यज्ञदत्तः प्रतिविधत्ते। देवदत्तस्य समासः, देवदत्तस्य यत् सम्यक् आशम अर्थात् भोजनादिकं यद् वर्तते तत्र यज्ञदत्तः शरावैः ओदनेन च प्रतिविधत्ते। एवं संग्रामं हस्त्यश्वरथ पदातिभिः एषु स्थलेषु अपि तत्र करणे एव तृतीया। अत्र शरावैः ओदनेन तो करणे एव तृतीया वर्तते। एवं संग्राम हस्त्यश्वरथ पदातिभिः इत्यापि करणे एव तृतीया वर्तते। तो अत्रापि अन्येन अन्यस्य विधिर्भवति। अत्र देवदत्तस्य समासैः ओदनेन च समासं भवति। एवमेव अत्रापि हस्त्यश्वरथ पदातिभिरेव संग्रामं भविष्यति। एवं इहापि अचा धातोर्यतं विधत्ते। अत्र अजन्तस्य अचा अजन्तेन तत्र धातुः यतं विधत्ते, तेन अकारेण प्रातिपदिकस्य इयं विधत्ते। अर्थात् अकारस्य प्रातिपदिकं यद् भवति अच यथा अचो यत् इति सूत्रं वर्तते। तो अचापि धातोः अच रूपः यः धातु तस्मात् अपि यत् प्रत्ययस्य विधानं भवति। अजन्तस्य धातोः अपि यत् प्रत्ययस्य विधानं भवति। एवं अकारेण प्रातिपदिकस्य अत इय अनेन तत्र विधानं भवति। तो एवं रीत्या अत्र विधानं क्रियते। अत्र विधि शब्दः यथा पूर्व उक्तं कर्मणि की प्रत्ययः वर्तते, येन इत्यत्र करणे तृतीया भवति। अर्थात् येन करणेन कार्यं विधीयते स शब्दः तदन्तस्य संज्ञा इत्यर्थः। एवं रूपेण एतस्य अर्थः निष्पद्यते। फलतः एतस्य अर्थस्य स्वीकारे सति अत्र इको एणिस् इत्यत्रापि तत्र इगन्तस्य न तत्र अर्थः न भवति। यतोहि अत्र इगन्तस्य किमपि तत्र विशेष्यम् इक एव वर्तते, किञ्चित् विशेषणं तस्य नास्ति। अथवा तत्र इक इत्यस्य किञ्चित् विशेष्यं नास्ति, यत्र इक इत्यत्र तदन्त विधिः स्यात् अत्र दोषः भवति। एवमेव दिव् इति पथिन इत्यत्रापि बोध्यम्। अत्र
पुनः अत्र विचारः भवति विशेषण विशेष भावयोः यथेष्टत्वं कथं जायते इति भाष्यकारः अत्र विचारयति अनेन वार्तिकेन। येन विधिस्तदन्तस् इति चेत् ग्रहणोपाधीनां तदन्तोपाधि प्रसंगः, अर्थात यत्र प्रातिपदिकानां धातूनां वा ग्रहणं वर्तते तत्रापि तदन्तोपाधि प्रसंगः स्यात्। एतस्य व्याख्यानं भाष्यकारः विदधाति। येन विधि तदन्तस् इति चेत् ग्रहणोपाधीनां तदन्तोपाधिता प्रसंगः। कथं? ये ग्रहणोपाधयः तेपि तदन्तोपाधयः स्युः। एतस्य किं तात्पर्यं भवति? ग्रहणोपाधि इत्यस्य किं तात्पर्यते? गृह्यते उच्चार्यते इति ग्रहणम्। ग्रहणस्य ये उपाधयाः ते ग्रहणोपाधयाः ते तदन्तस्य संज्ञिनः प्राप्नुवन्ति। यतो हि संज्ञा संज्ञि प्रत्यायने विशेष विशेषणापन्ना, तत्र कथम आत्मनः विशेषण संबंध अनुभवेत् इत्यर्थः। यथा अत्र विचार्यते अग्रे यत् तत्र को दोषः, इत्थं स्वीकार्य दोषः कुत्र भवति? उतश्च प्रत्ययाद संयोग पूर्वात् इत्यत्र असंयोग पूर्व ग्रहणम उकारांत विशेषणम स्यात्। असंयोग पूर्वम यद उकारांतम एवं रूपेण अत्र एतस्य स्वरूपं स्यात्। सूत्रस्य उच्यते तत्र को दोषः भवतु नाम, तो असंयोग पूर्व ग्रहणेन इहैव पर्युदासः स्यात् अक्षुणिः तक्षुणिः, अर्थात यत्र उकारः उकारान्तं तत्र स्वरूपं वर्तते तत्रैव स्यात्। अत्र धातोः अक्षुणिः तक्षुणिः इत्यत्र तु भवति तादृशं स्वरूपम्, किन्तु आप्नुहि शक्नुहि इत्यत्र न स्यात्। आप्नुहि शक्नुहि इत्यत्र कथं न स्यात्? यतो हि अत्र आप्नुहि शक्नुहि इत्यत्र यस्वरूपं वर्तते तत्र अत्र श्नु प्रत्ययः वर्तते। अक्षुणिः तक्षुणिः इत्यत्र तु उ प्रत्ययः वर्तते। अतः अत्र कश्चन दोषः आपतति इति विचारः। एवमेव उदोष्ठपूर्वस्य इत्यत्रापि ओष्ठपूर्वग्रहणं तत्र ऋकारान्त विशेषणं स्यात्। तदापि उच्यते तत्र को दोषः? ओष्ठपूर्वग्रहणेन इह प्रसंकीर्णम्, अत्र संकीर्णम् इत्यत्र तु स्यात्, किन्तु इह न स्यात्। निपूर्ताः पिण्डाः, अत्र प्री धातुः वर्तते, अत्र न भवितुमर्हेत्। तात्पर्यं यत् उकारान्तं यत् स्वरूपं वर्तते, ऋकारान्तं यत् स्वरूपं वर्तते तत्र तु कार्यं भवितुमर्हेत्। यदा उरूपं कार्यं वर्तते निरूपं तत्र ऋरूपं कार्यं वर्तते तत्र एतेषां सूत्राणां प्रवृत्तिर्न भवितुमर्हेत्। तत्र तदन्तस्य स्वरूपस्य एव न सिद्धिः स्यात्। अत एव अत्र समाधानतया भाष्यकारः कथयति सिद्धं तु विशेषण विशेष्ययोर् यथेष्टत्वात्, अर्थात् सिद्धमेतत् कार्यं सिद्धं भवति। कथं? यथेष्टं विशेषण विशेष्ययोर् योगः भवति। यथेष्टं नाम येन तत्र अभीष्टस्य सिद्धिर्भवेत् तया रीत्यैव विशेषण विशेष्ययोः योगः करणीयः, योगानां सम्बन्धः करणीयः। यावता यथेष्टव्यम् यह तावत् उतश्च प्रत्ययाद संयोग पूर्वात् इत्र असंयोग पूर्वात् इति यद विशेषणं वर्तते
तद उकारान्तस्य विशेषणं नास्ति, न असंयोग पूर्वग्रहणे उकारान्तं विशेष्यते। किम तर्हि उकारः एव विशेष्यते, अर्थात अत्र असंयोग पूर्वात् उकारात्, असंयोग पूर्वात् उ प्रत्ययात्, अत्र एव तत्र भाष्यकारः कथयति किं तर्हि उकारे विशेष्यते, उकारः यः असंयोग पूर्वः तदन्तात् प्रत्ययात्, तो इत्थं स्वीकार्य अत्र दोषः न भवति। एवमेव उदोष्ठपूर्वसित्यत्रापि अत्र ओष्ठपूर्वग्रहणेन ऋकारान्तं न विशेष्यते, किं तर्हि ऋकारः एव विशेष्यते, अर्थात ऋकारः यः ओष्ठपूर्वः तदन्तस्य धातोः एवं रूपः अर्थः एतस्य करणीयः भवति, तेन दोषः न जायते। एवमेव किन्तु एतत् यत् सूत्रं वर्तते येन विधिस्तदन्तस्य, एतस्य सूत्रस्य तावत् सर्वत्र प्रवृत्तिर्न भवति, क्वचित् एतस्य बाधोऽपि जायते। क्व बाधः जायते? समास प्रत्यय विधौ प्रतिषेधः, समास विधौ प्रत्यय विधौ च प्रतिषेधः वक्तव्यः, अर्थात तत्र विशेषण तदन्तसंज्ञकः न भवति इत्यर्थः। समास विधौ यथा द्वितीया श्रिताति उदात्तस्य प्राप्तापन्न इति सूत्रेण समासः भवति, द्वितीया तत्पुरुष समासः, तत्र श्रितादि प्रकृतिकः समासः अत्र भवति चेत् श्रितादितेन श्रितान्तस्य तत्र ग्रहणं क्रियते, तत्र एतत् सूत्रस्य प्रवृत्तिर्न भवितुमर्हेत्। तेन नरकं श्रितः कष्टं श्रितः नरकश्रितः कष्टश्रितः इति प्रयोगो सिद्ध्यतः, किन्तु परमश्रितः इति प्रयोगः न स्यात्। अतः चेत् येन विस्तदन्तस्य सूत्रस्य प्रवृत्तिः स्यात् तर्हि परम कष्टं परमश्रितः, कष्टं परमश्रितः इत्यत्रापि विधानं स्यात्, किन्तु इत्थं व्याख्यानेन अर्थात् समास प्रत्ययो विधे प्रतिषेधः इति वाक्यस्य स्वीकारात् अत्र दोषः न भवति। यतोहि श्रितादि प्रकृतिक सुबन्तस्यैव तत्र ग्रहणं भवति, श्रितान्त प्रकृतिक सुबन्तस्य ग्रहणं तत्र न भवितुमर्हति एतस्य सूत्रस्य अप्रवृत्तेः। एवमेव प्रत्यय विधि विषयेपि यथा नडादिभ्यः फक् इति सूत्रं वर्तते, नाडायन हि तत्र रूपः सिद्ध्यति नडस्य अपत्यं नाडायन, किन्तु अत्रापि चेत् सूत्रनड इति शब्दः भवति, तो सूत्रस्य अपत्यं सौत्रनाडिः इति प्रयोगः भवति, तत्र अति इति तत्र इय प्रत्ययः भवति, तत्र उभयपदवृद्धौ सत्यां सौत्रनाडी इति रूपं निष्पद्यते, तत्र फग् इति प्रत्ययः न भवति। अतएव यतोहि अत्र अन्यथा किं स्यात्, नडाद्यन्तस्य अपि फक् प्रत्ययः सौत्र नाडायनः इति रूपं स्यात्, सौत्रनाडी इति रूपं न स्यात् इति अनेन स्पष्टं भवति यत् समास विधि विषये प्रत्यय विधि विषये एतस्य सूत्रस्य प्रवृत्तिर्नैव जायते। परन्तु तत्रापि प्रश्नः भवति, किं सामान्येन ये ये प्रत्ययाः तेषु सर्वेषु प्रत्ययेषु तत्र समास प्रत्यय विधौ इति प्रतिषेधः प्रवर्तते, सर्वेषु समासेषु च समास प्रत्यय विधौ प्रतिषेधः इति प्रतिषेधवाक्यं प्रवर्तते, उच्यते नेत्या, अर्थात् सर्वत्र नास्ति। एतस्यापि अपवादवार्तिकं वर्तते उगिद वर्ण ग्रहण वर्ज्यम्, यत्र उगिद ग्रहणं भवति यत्र च वर्ण ग्रहणं भवति तत्र एषा परिभाषा या एषा तत्र एतद् वाक्यं न प्रवर्तते। उगिद ग्रहणं यथा उगितस्य इति सूत्रं वर्तते, या उगित शब्दः स्त्री प्रत्यय तत्र स्त्री वाचकः तस्मात् ङीष् प्रत्ययः भवति, तेन भवति इत्यत्र भवत् शब्दात् भवति तत्र महत् शब्दात् अत्र भवति अति भवति भवति महति इति रूपं निष्पद्यते। एवमेव अत्र यद्यपि अत्र प्रत्ययविधि वर्तते,
चेत प्रत्यय विधि विषये विशेष अत्र सत्वात् अत्रापि चेत प्रवृत्ति स्यात् समास प्रत्यय विधौ प्रतिषेध इति प्रतिषेधस्य तर्हि अत्र तदन्त विधि न स्यात् तदन्त विध्यभावे अति भवति अति महति इत्यत्र ङीष प्रत्ययः न भवितुमर्हेत् इति अयम् अत्र दोषः आपतति। अतः समास प्रत्यय विधौ प्रतिषेधः भवति किन्तु यत्र उगित ग्रहणं वर्तते यत्र वर्ण ग्रहणं वर्तते वर्ण ग्रहणं यथा अत इय अत इत्यत्र अकारस्य वर्णस्य ग्रहणं वर्तते चेत् अत्र प्रवृत्तिः न स्यात् येन विधिस्तदन्तस्य तेन दाक्षी प्लाक्षी इत्यस्य सिद्धिः न स्यात् इति सूत्रं व्यर्थं स्यात् तत्रोच्यते व्यर्थं तु न स्यात्। अस्ति चेदानीं कश्चित् केवलः अकारः प्रातिपदिकः यदर्थो विधि स्यात् भाष्यकारः कथयति अर्थात् एतत् अति सूत्रं सर्वथा अनर्थकं वा स्यात् अथवा किंचित एवं भूतं प्रातिपदिकं वर्तते अकार मात्रं यत्र एतस्य तत्र प्रवृत्ति भवितुमर्हेत् उच्यते अस्ति इत्याह। किमस्ति अतत् सततम् इति ओह अत सातत्य गमने इति धातोः अत्र ड प्रत्यय कृते सति अत्र अ इति रूपं निष्पद्यते तो तस्य अस्यापत्यम् इति विग्रहे अत इत्यत्र इ कृते सति इह इति रूपं भवति। तो एवं सूत्रस्य चरितार्थः तु भवति किन्तु दाक्षी प्लाक्षी इत्यादिषु अस्ति तु एतस्य प्रवृत्ति न भवितुमर्हेत् फलतः अयं दोषः जायते। अतः अनेन सिद्ध्यति येन विधिस्तदन्तस्य इति चेत् सूत्रं वर्तते विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य रूपस्य इति अर्थं तस्य निष्पद्यते किन्तु एतस्य प्रवृत्तिः समासविधौ प्रत्ययविधौ न भवति किन्तु तत्रापि यत्र उगित ग्रहणं वर्तते यत्र वर्ण ग्रहणं वर्तते तस्य एतस्य सूत्रस्य प्रवृत्तिर्भवति अर्थात् समास प्रत्ययो विधौ प्रतिषेधः इति प्रतिषेधः एतस्मिन् विषये न प्रवर्तते इत्यर्थः। एवं रूपं तत्र व्याख्यानं सञ्जातम्। अधुना तत्र उच्यते यत्र एवं भूताः प्रत्ययाः ये च न आदौ भवन्ति न अन्ते भवन्ति तेषां ग्रहणं कथं स्यात् तत्र तदन्त विद्यादिकार्यं कथं भवितुमर्हेत्। एवं भूताः के प्रत्ययाः एवं भूतं प्रत्ययद्वयम् अकच प्रत्ययः श्नम् प्रत्ययः अकच प्रत्ययः टेः प्राक् भवति स्नम् प्रत्ययः तत्र यह अन्त्यः अच वर्तते तस्मात् परः भवति। एवं एतेषां प्रत्ययानां विधानं कुत्र वर्तते अकच प्रत्ययस्य विधानं भवति सर्वनाम संज्ञकेभ्यः अव्यय संज्ञकेभ्यः स्नम् प्रत्ययस्य विधानं भवति रुदादिगाणि पठिताः ये धातवः सन्ति तेभ्यः तो तेषां विधानं तत्र कर्तव्यं कथम् अत्र स्यात् यथा अकच प्रत्ययस्य विधानं भवति सर्वशब्दात् स्वशब्दात् तेन सर्वकः स्वकः इति रूपं जायते तत्र बहुवचने सर्वके स्वके इति भवति। एवं अव्यय संज्ञकः शब्दः वर्तते उच्चैः इति शब्दः नीचैः इति शब्दः तस्मात् यदा अकच प्रत्यय यदाभ्यां क्रियते तदा उच्चकैः नीचकैः भवति। अत्र अव्ययत्वेन एतेषां ग्रहणं कथं स्यात्। एवं यत्र श्नम् प्रत्ययस्य विधानं भवति यदा विधारणे चिदिर्दविधीकरणे अत्र लट् लकारे तिप् प्रत्यये अनन्तरं सार्वधातुक संज्ञायां जातायाम् अत्र रुदादिभ्यः श्नम् इति सूत्रेण मृत्योन्त्यात् परः इति साहाय्येन अत्र श्नम् प्रत्ययस्य विधाने सति भिन्नत्ति छिन्नत्ति भवति। तो अत्र तदन्त विधि तदादि विधि न भवितुमर्हेत् किं पुनः कारणं न सिद्ध्यति तो इह तस्य वा ग्रहणं भवति तदन्तस्य वा न चेत् तत्
नापि तदन्तम्, अर्थात अत्र ग्रहणं भवति कस्य, अत्र तस्य वा ग्रहणं भवति तदन्तस्य। यतो हि सूत्रस्य किं स्वरूपं वर्तते, येन विधिस्तदन्तस्य, विशेषं तदन्तस्य विधि, तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य, अर्थात तस्य अर्थात प्रत्ययस्य कार्यं भवति अथवा प्रत्ययान्तस्य कार्यं भवति। अत्र किमपि नास्ति, नापि तस्य तत्त्वेन ग्रहणं नापि तदन्त्वेन ग्रहणं भवितुमर्हति। तो कथम अत्र विचारः स्यात्, कथम अत्र तदन्त विधानं स्यात्। एतस्य विषये वार्तिककारः कात्यायनः वदति, सिद्धं तु तदन्तान्तवचनात्, अर्थात अत्र तदन्तस्य इत्यस्थाने तदन्तान्तस्य इति स्वरूपं करणीयम्। सिद्धमेतत् कथं, तदन्तान्तवचनात्, तदन्तान्तस्य इति वक्तव्यम्, अर्थात तदन्तान्तस्य संज्ञा स्यात्। तत्र प्रश्नः भवति, तदन्तान्तस्य इत्यस्य किं तात्पर्यम्। तो तस्य अन्तः तदन्तः, तस्य अन्तः इति तदन्तः, तस्य सर्वादिगणस्य, सर्वस्य या सर्वनाम संज्ञकस्य या अव्यसंज्ञकस्य यह अन्तः, अन्तः मध्ये वर्तते सः तदन्तः, और तदन्तः अन्तः यस्य असौ तदन्तः। एतस्य व्याख्यानमपि विचारयति, कथयति, तदन्तान्तस्य अन्तः तदन्तः, तदन्तः अन्तः यस्य तदिदं तदन्तान्तं तस्य तदन्तान्तस्य इति। तो एवं अत्र विचारः भवति, यथा सर्वशब्दस्य यः अन्तः अकारः सः अन्तः अस्य सर्वक शब्दस्य, एवं सर्वक शब्दस्य ग्रहणं भवति। एवमेव अत्र धातोः, अत्र यः रुध धातु यः भिद धातुः भवति, तो भिद धातोः अन्तः कः, दकारः, सः अन्तः अस्य, एवं रूपेण भिनद इत्यस्य छिनद इत्यस्य ग्रहणं स्यात्। एवं तदन्तान्तत्वम् एतस्य जायते। तो तदन्तस्य, तस्य अन्तः तदन्तः, तस्य प्रातिपदिकस्य अर्थात् सर्वादिगणपठितस्य अव्ययस्य अथवा धातोः अन्तः नाम तस्य अन्तिम वर्णः, सः अन्तः यस्य समुदायस्य तादृशः समुदायः। यथा अत्र एतस्य व्याख्यानं यत् कृतं वर्तते, यथा अत्र भिद धातुः वर्तते, तस्य अन्तः कः भवति, दकारः इति, दान्तः भवति भिद इति। तो तादृशः तदन्तः दकारः अस्ति अन्तः यस्य समुदायस्य, स समुदायः भिनत् इति भवति, छिनत् इति भवति। एवं सर्व इत्यत्रापि तस्य सर्वस्य अन्तः यः अन्त्यावयवः कः, अकारः इति तदन्तत्वेन सर्वघटकस्य अकारस्य ग्रहणं भवति। तदन्तः अन्तः यस्य, अर्थात् सः अकारः अन्तः यस्य, एवं भूतः समुदायः सर्वकः इति भवति, तस्य ग्रहणं जायते। तो अनया रीत्या एतेषां समाधानं कर्तुं शक्यते। अतः अत्र अकच विषये, स्नम विषये दोषः न भवति। एवं समाधानम् अत्र दीयते। प्रश्नः भवति, तर्हि येन विधिस्तदन्तान्तस्य इति सूत्रस्य रूपं करणीयं वा अथवा न करणीयम्। उच्यते तत्र स तर्हि निर्देशः कर्तव्यः न कर्तव्यः। तर्हि किं स्यात्, उत्तरपदलोपः अत्र द्रष्टव्यः। कथं, यथा उष्ट्रमुखं मुखं यस्य उष्ट्रमुखः खरमुखः, एवं यहापि तदन्तः अन्तः यस्य स तदन्तः तदन्तस्य। अर्थात अत्र पूर्वपदं यद् वर्तते तदन्तः इति, तस्य यः अन्तः अन्तशब्दः तस्य लोपः भवति। अनन्तरं तदन्तः एव शब्दः तत्र अवशिष्यते,
तस्य तदन्तस्य अतः येन विधिस्तदन्तस्य सूत्रकरणेऽपि न हानिः अनयैव रीत्या तत्र समाधानं भवितुमर्हति। अग्रे तत्र विचारः भवति तदेकदेश विज्ञानाद् वा सिद्धम् अथवा अत्र अन्यत् समाधानमत्र दीयते। तद एकदेश विज्ञानाद् वा पुनः सिद्धमेतत् तदेकदेशभूता तद्ग्रहणेन गृह्यते। यथा गंगा यमुना देवदत्त अनेन अनेका नदी गंगा अनेका नदी गंगा यमुना च प्रविष्टा गंगा यमुन ग्रहणेन गृह्यन्ते। यथा गंगायाम् अनेकाः नद्याः प्रविष्टा भवन्ति, यमुनायामपि अनेकाः नद्याः प्रविष्टा भवन्ति, तासां मेलनं सञ्जातं वर्तते। तासां समासां नदीनां तत्र जलं गंगायां यमुनायां वा वर्तते, किन्तु तेषां ग्रहणं पृथक्तया तत्तद् नाम्ना न भवति, अपितु गंगा पदेनैव भवति, यमुना पदेनैव भवति। एवमेव अत्रापि एवमेव तथा यथा देवदत्तस्य पत्नी देवदत्ता वर्तते, सा गर्भवती वर्तते, तो देवदत्ता ग्रहणेनैव देवदत्तायाः यः गर्भः भवति तस्यापि ग्रहणं भवति। एव अत्रापि तथैव यः अकच् प्रत्ययः मध्ये विहितः यः श्नं विहितः तस्यापि तदन्तत्वेन ग्रहणम् अत्र भवितुमर्हेत् न कश्चन दोषः इति अथवेत्यादिना अथवा वा इत्यस्य तत्र तात्पर्यम् आगच्छति। भाष्यकारः एतस्मिन् विषये वदति विषमः उपन्यासः। ये केचित् शब्दाः अक्त परिमाणानाम् अर्थानां वाचकाः भवन्ति, य एते संख्या शब्दाः परिमाण शब्दाश्च पंचसप्तेति एकेनाप्यपायेन भवन्ति द्रोणः खारी आढकमिति नैवाधिके भवन्ति न न्यूनम्। केचित् यावदेव तद्भवति तावदेव आहुः, य एते जाति शब्दाः गुण शब्दाश्च तैलं घृतम् इति खार्यायामपि भवन्ति द्रोणेऽपि। शुक्लः नीलः कृष्णः इति हिमवत्यपि भवन्ति, वटकणिका मात्रेऽपि द्रव्ये भवन्ति। इमाश्चापि संज्ञाक्त परिमाणानाम् अर्थानां क्रियन्ते ताः केन अधिकस्य स्युः। किं तात्पर्यम् एतस्य? तत्र अक्त परिणाम शब्दः अत्र आगतः। अक्त परिमाण इति शब्दस्य अर्थः भवति परिच्छिन्न परिमाणम्। तत्र एवं वर्तते यथा अत्र अक्त परिमाणानाम् अर्थानां वाचकाः भवन्ति, यथा संख्यावाचकाः शब्दाः परिमाणिवाचकाः शब्दाः वर्तन्ते। यथा पंच इति संख्या यदा पंच जनाः भवन्ति तदैव पंच इत्यस्य व्यवहारः भवति। सप्त जनाः या सप्त वस्तूनि यदा सन्ति तदैव सप्त इति व्यवहारः भवति। एकस्यापि आधिक्ये न्यूने वा सति पंच इति सप्त इति व्यवहारः न भवति कुत्रापि। एवमेव द्रोणः शब्दः, खारी इति शब्दः, आठकम् इति शब्दः, तया द्रोण परिमितं यत् स्वरूपं जायते तत्रैव द्रोणः इति व्यवहारः। खारी परिमितं यत् स्वरूपं वर्तते अन्नादेः तत्रैव खारी इति प्रयोगः, एवमेव आढकम् इति प्रयोगः। किंचित् न्यूने वा किंचित् अधिके वा सति तत्र द्रोणः खारी आढकम् इत्यस्य प्रयोगः न भवितुमर्हति। एवमेव केचित् यावदेव तद्भवति तावदेव आहुः, अर्थात ये यादृशा भवन्ति यादृशं येषां स्वरूपं वर्तते तादृक्त्वेनैव तेषां ग्रहणं भवति। यथा जाति शब्दः गुण शब्दः, अत्र तैलं भुक्तं घृतं भुक्तं या तैलं घृतं, तो अल्पमात्रमपि तैलं तैलं कथ्यते। खार्यामपि
तत्र तैलमिति व्यवहारः घृतमेव इति व्यवहारः द्रोणेपि तथैव व्यवहारः भवति। एवमेव शुक्लः लीलः कृष्णः इति रङ्गवाचिनः शब्दाः सन्ति। ते हिमवत्यपि भवति, अर्थात हिमवती अपि शुक्लः हिमवान् इति प्रयोगः जायते। तो अर्थात हिमवत् परिमाणं यस्य भवति तत्रापि शुक्लः नीलः कृष्णः इति रूपं तत्र व्यवहारः भवति। वटकणिका मात्रेपि द्रव्ये केवलम् अतीव अल्पं यद्द्रव्यं भवति तत्रापि तादृशः एव व्यवहारः भवति। तो एवं इमाश्चापि यः संज्ञा अर्थात सर्वसंज्ञा सर्वनाम संज्ञा एवमेव तत्र अव्यय संज्ञा धातु संज्ञा, तो एताः अपि संज्ञाः परिमाणानाम् अर्थानां क्रियन्ते। तो यदा कश्चन तत्र अधिकः सम्बद्धः भवति तदा तेन धातुत्वेन प्रातिपदिकत्वेन वा तेषां ग्रहणं कथं भवितुमर्हति? सर्वत्वेन सर्वनामत्वेन तेषां ग्रहणं कथं भवितुमर्हति? एवं विचारे सति भाष्यकारः तस्य समाधानं वदति। एवं तर्हि आचार्य प्रवृत्ति ज्ञापयति तदेकदेशभूतं तद्ग्रहणेन गृह्यते। इयमेव परिभाषा तत्र अन्यत्र पठिता वर्तते तन्मध्ये पतितः तद्ग्रहणेन गृह्यते इत्यर्थः। यदयं नेमदसोरकोः इति सककारयोः हृदमदोः प्रतिषेधं साधते। तो नेदमदसोरकोः इति सूत्रे अकोः इत्यत्र अकोः इदमेदसोः नो इति कथितम्। तो यदा प्राप्तौ सत्यां निषेधः, यदा अकच विशिष्टस्य इदं शब्दस्य अदः शब्दस्य एतस्य आदेशस्य प्राप्ति भवितुमर्हति तदैव निषेधः स्यात्। तो सककारयोः इदमेदसो यत् प्रतिषेधं वर प्रतिषेधं तत्र कथितवान् सूत्रकारः, तर्हि अनेन ज्ञायते यत् इदम् एतत् शब्दयोः सककारयोरपि तत्र सर्वनामत्वं वर्तते एव, अतएव एतादृशः निषेधः। कथं कृत्वा ज्ञापकम् इति कथयत्यपि इदमसो कार्यमुच्यमानं कः प्रसङ्गः यत् सककारयोः स्यात् पश्यतु आचार्यः तदेकदेशभूतं तद्ग्रहणेन गृह्यते इति रीत्या सककारयोरपि तत्र प्राप्ति स्यात् तन्न भवेत् एतदनेदमदसोरकोः इति सूत्रे एतादृशः निषेधः तत्र कृतः वर्तते सचरितार्थः भवति। इत्थम् एतस्य व्याख्यानं तत्र संजातं तेन ज्ञायते येन विधिस्तदन्तस्य इति सूत्रस्य रूपम् आगतं। तदन्तस्य इत्यत्र तदन्तान्तस्य इति यत् स्वरूपं वर्तते तत्रापि तत्र उष्टमुखीव तत्र समास विधाने सति तदन्तस्य इति रूपं जायते। अथवा तत्र एतदे तत्र एकदेश विज्ञानात्वादि सिद्धं भवति इत्यत्रापि वर्तते। अथवा इत्यनेन तदेकदेश विधाने तद्देशैकभूतं तद्ग्रहणे रीते इत्यनेन यत् समाधानं जातं तत्समाधानं समीचीनं प्रतीयते। अतएव अथवेत्यादिना एतस्य व्याख्यानस्य पार्थक्यम् अत्र साधितम्। अत्र विचारः भवति एतत् सूत्रं तत्र एतत् सूत्रस्य कानि प्रयोजनानि सन्ति यदर्थम् एतत् सूत्रम् आवश्यकं भवति, कानि पुनः अस्य योगस्य प्रयोजनानि। भाष्यकारः कथयति प्रयोजनं सर्वनामाव्यय संज्ञायाम् अर्थात् सर्वनाम संज्ञायाम् अव्यय संज्ञायाम् एतस्य सूत्रस्य प्रयोजनं वर्तते। यथा सर्वे परम सर्वे, विश्वे परम विश्वे, उच्चैः परमोच्चैः, नीचैः परम नीचैः। अत्र सर्वे इति शब्दस्य यथा ग्रहणं भवति अत्र सर्व शब्दस्य अत्र जस् प्रत्येक जसाशीत सर्वनामत्वे जसाशी इसी आदेशे गुणाधिकारी सति सर्वे इति सिद्धि। एवं परम सर्वेत्यस्यापि ग्रहणं भवति येन विधिस्य
येन विधिस्तदन्तस्य सूत्रस्य स्वीकारे, अन्यथा परम सर्वैत्यस्य ग्रहण न स्यात्, तेन परम सर्वे इति स्वरूपं न स्यात्। एवं विश्वे परम विश्वे उभयोर्ग्रहणमत्र भवति। एवं अव्ययपदेन उच्चैः इत्यस्यापि ग्रहणं भवति, परमोच्चैः इति शब्दस्य ग्रहणं भवति, नीचैः इति शब्दस्य ग्रहणं भवति, परम नीचैः इति शब्दस्य ग्रहणं भवति। यतो हि सर्वशब्दः सर्वनाम तत्र संज्ञा अन्वर्थ संज्ञा वर्तते। तो यत्र अन्वर्थत्वं वर्तते यस्मिन् समुदाये तस्य सर्वनाम संज्ञा स्यात्। अतएव अत्र यथा सर्वैत्यस्य ग्रहणं तथैव अन्वर्थ संज्ञा बलेन अत्र परम सर्व इत्यस्यापि ग्रहणं भवति। एवमेव उच्चैः इत्यत्रापि अव्ययत्वेन यथा उच्चैः इत्यस्य ग्रहणं भवति तथा परमोच्चैः इत्यस्यापि ग्रहणं भवति। एवं रीत्या एतस्य सूत्रस्य एतत् प्रयोजनं भवति। अपरं प्रयोजनं वदति उपपदविधौ भायाढ्यादिग्रहणं प्रयोजनम्। उपपदविधौ तथा उपपदे सति तत्र धातोः कार्यं विधीयते। यथा भयंकरः अभयंकरः, आढ्यंकरं स्वाढ्यंकरं करणम्, अत्र खच् प्रत्ययः वर्तते। तो अत्र भयं करोति, अभयं करोति, आढ्यं करोति, स्वाढ्यं करोति। तो अत्र भाष्याढ्ये तद्धिते इत्यत्र अत्र किं भवति, अत्र भय शब्दात् उपपदे अभय शब्दस्य भय शब्दात् उपपदे अत्र कार्यं भवति क्री धातोः। अनेन सूत्रेण तत्र अभय भयांत इत्यस्यापि ग्रहणे स्यात्। एवमेव यथा आढ्यम उपपदमादाय क्री धातोः कार्यं भवति, ख्युन् प्रत्ययः वर्तते अत्र। तथैव आढ्यन्तस्यापि उपपदे सति कार्यं स्यात्। अतः उपपदविधौ भयाढ्यादि ग्रहणमपि करणम् एतत् सूत्रस्य प्रयोजनं वर्तते। एवं गीप विधा वुगिद ग्रहणं प्रयोजनम्। यथा अत्र भवति इत्यत्र उगित अत्र भवत् शब्दः वर्तते, तस्मात् स्त्रीत्व विवक्षायां उक्तस्य भवति भवति इत्यत्र भवति। एवमेव अत्र तदन्त भी तत्र उगित ग्रहणस्य सत्त्वात् अति भवति इत्यत्रापि स्यात्। महति इत्यत्र यथा भवति तत्र अति महति इत्यत्रापि ङि प्रत्ययः स्यात्। तदर्थम् एतत् प्रयोजनं करणीयम्। प्रतिषेधे स्वस्रादि ग्रहणं प्रयोजनम् एतस्य वर्तते। तस्वसा परम स्वसा, दुहिता परम दुहिता, एतेषामपि शब्दानां ग्रहणम् अत्र भवितुम् अर्हति। एवं अपरिमाण विस्तादि ग्रहणं च प्रतिषेधे प्रयोजनम्, अर्थात अपरिमाण विस्ताचित कम्बलेभ्यो न तद्धिति लुकि इत्यादि विषयेपि तत्र तदन्तस्य ग्रहणाय एतत् सूत्रम् आवश्यकं वर्तते। यथा द्विविस्ता द्विपर्वविस्ता, अत्रापि एतत् सूत्रस्य प्रवृत्तिः जायते। त्रिविस्ता त्रिपर्वविस्ता, अत्र एवं अत्रापि तत्र तदन्तस्य विधानेपि तत्र कार्यं स्यात् इति वर्तते। एवं दितिग्रहणं च प्रयोजनं वर्तते। दितेरपत्यं दैत्यः, तेन अदितेः अपत्यम् आदित्यः इत्यत्र भवति। अत्र अदितिग्रहणं न कर्तव्यं भवति इति लाघवं जायते। एवं रोण्या अण् प्रयोजनम् अण्ग्रहण प्रयोजनं वर्तते। यथा आजकरोहणः आजकरोणः सहि करोणः, अत्रापि
तत्र कार्यं भवति। यथा आजकरोण इत्यत्र भवति तथा सहि करोण इत्यत्र भवति। तो इत्थम् अन्ये तत्र प्रयोजनं वर्तते। तदर्थम् एतस्य सूत्रस्य प्रयोजनाय एतत् सूत्रम् आवश्यकं भवति। अग्रेपि तत्र भूयान् विचारः वर्तते, यतो हि समयः आयाति। तस्य प्रतिपादनस्य कृते अधिकः समयः अपेक्षितः कृत्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।